नमस्कारः मित्राणि, अभिनन्दनानि, शुभाशयाश्च। मित्राणि, ये राष्ट्रीयसंस्कृतविश्वविद्यालये विद्यावारिधि कृते साक्षात्कारं दत्तवन्तः तेषां फिनाल् सिलेक्शन् लिस्ट् आगतम् अस्ति एड्मिशन् कृते। तर्हि या सूचना अस्ति पश्यन्तु। नेशनल् सैन्स् यूनिवर्सिटी तिरुपति विद्यावारिधि PhD 23-24 एड्मिशन् सिलेक्शन् लिस्ट्। मित्राणि, यत्र या सूचना अस्ति साहित्यविभागमेव विहाय अन्यविभागानाम् एव मेरिट् लिस्ट् आगतः अस्ति। साहित्यविभागस्य अपि शीघ्रमेव फिनाल् मेरिट् लिस्ट् आगमिष्यति इति सूचना अस्ति। तर्हि एड्मिशन् डेट् पश्यन्तु। एप्रिल् मासस्य 14 दिनाङ्के भविष्यति। 14 एप्रिल् 2024 आन्लैन् माध्यमेन एव एड्मिशन् भविष्यति। अत्र लिङ्क् अस्ति, भवन्तः अत्र क्लिक् कृत्वा तत्र फीस् पेमेण्ट् कर्तुं शक्नुवन्ति। यदि कापि समस्या अस्ति, शङ्का अस्ति चेत् एकाडेमिक् विभागेन सह एव तत्र परामर्शं कृत्वा पेमेण्ट् कुर्वन्तु। अत्र पश्यन्तु, मेरिट् लिस्ट् अस्ति। पुराण इतिहास, वेदव्यास, रिसर्च पब्लिकेशन्, तथैव धर्मशास्त्र, फलति ज्योतिष, सिद्धान्त ज्योतिष, न्यायमध्ये तु तथैव न केण्डिडेट् फौण्ड् एलिजिबल्, नाम अत्रैव कापि नास्ति मेरिट् मध्ये। साङ्ख्ययोग, मीमांसा, आगम, द्वैतवेदान्त, वैदिकवेदान्त, तथैव व्याकरण। साहित्यविभागस्य अपि शीघ्रमेव मेरिट् प्रकाशिता भविष्यति।